श्री गुरुभ्यो नमः हरिः ॐ अथ श्रीगणपति अथर्वशीर्षम् ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् भर्तासि त्वमेव सर्वम् खल्विदम् ब्रह्मासि त्वम् साक्षादात्मासि नित्यम् ऋतम् वच्मि सत्यम् वच्मि अवत्वम् माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवादूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरास्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो माम् पाहि पाहि समन्तात् त्वम् वाङ्मयस्त्वम् चिन्मयः त्वमानन्दमयस्त्वम् ब्रह्ममयः त्वम् सच्चिदानन्दाद्वितीयोऽसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् ज्ञानमयो विज्ञानमयोऽसि सर्वम् जगदिदम् तत्त्वो जायते सर्वम् जगदिदम् तत्त्वस्तिष्ठते सर्वम् जगदिदम् त्वैलयमीष्यते सर्वम् जगदिदम् त्वयि प्रत्येते त्वम् भूमिरापो नलो हिलो नभः त्वम् चत्वारि वाक्पदानि त्वम् गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वम् देहत्रयातीतः त्वम् कालत्रयातीतः त्वम् मूलाधारस्थितोऽसि नित्यम् त्वम् शक्तित्रयात्मकः त्वाम् योगिनोऽध्यायन्ति नित्यम् त्वम् ब्रह्मा त्वम् विश्वस्त्वम् रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमा त्वम् ब्रह्मभूर्भुवः स्वरोम् गणाधीम् पूर्वमुच्चार्या वर्णाधीम् तदनन्तनम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण रुद्धम् एतत्तव मनुस्वरूपम् दकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चारूपम् बिन्दुरुत्तररूपम् नादस्तन्धानम् सगम्भिता सन्धिः सैषा गणेशविद्या गणकऋषिः निचर्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एतदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एतदन्तम् चतुरहस्तम् पाशमम् कुशधारिणम् रदन्तपरदम् हस्तैः बिभ्राणम् शतध्वजम् रक्तम् दम्भोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनम् देवम् जगत्कारणमच्युतम् आविर्भूतम् च दृष्ट्यादो प्रकृते पुरुषात्परम् एवम् जायति यो नित्यम् स योगी योगिनाम् वरः
ॐ नमो व्रातपतये नमो गणपतये नमः प्लमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरवरदमूर्तये नमो नमः एतदथर्वशीर्षयोधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतस्सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो पापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमसर्वशीर्षमशिष्टायन देयम् यो यदि महाध्यास्यते स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चते स वाग्मी भवति चतुर्थ्यामनत्वम् जपति स विद्यावान् भवति इत्यथर्वणवाक्यम् ब्रह्माध्यावरणम् विद्वान्नभिवेति कदाचनेति यो दूर्वाम् पुरैर्यजति स वै श्रवणोपमो भवति यो राजैर्यजति स यशोवान् भवति समेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यः समिद्भिर्यजति स सर्वम् लभते स सर्वम् लभते अस्तौ ब्राह्मणान् सम्यग्रायित्वा सूर्यवर्चस्मी भवति सूर्यग्रहे महानद्याम् प्रतिमासन्निधौ वा धत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवम् वेद इत्युपनिषत् ॐ सहना भवतु सहनो भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हरिः ॐ